అది కూడా వచ్చిందని తెచ్చుకుందా అని చూసి. श्रीगुरुभ्यो नमः। हरिः ओम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे। तदैव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदैव विद्याबलं दैवबलं तदैव लक्ष्मीपदे तेऽङ्घ्रेतुं स्मरामि। आपदामपहर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते। तक्षयद्वारा श्रीपरमेश्वर उद्दिश्य परमेश्वर प्रीत्यर्थं शुभाभ्यां शुभे शोभने अभ्युदय मुहूर्ते श्री महाविष्णु आज्ञेय प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेत वराहकल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य आग्नेय प्रदेशे कंचीकावेरी मध्यप्रदेशे स्वगृहे समस्तदेवता ब्राह्मण हरिहर गुरुचरण सन्निधौ अस्मिन्नो वर्तमानेन व्यावहारिक चान्द्रमानेन प्रभवादि षष्टि संवत्सराणां मध्ये श्री क्रोधिनाम संवत्सरे दक्षिणायने वर्ष ऋतौ श्रावणमासे शुक्लपक्षे पंचम्यां वासरः वासरस्तु भृगुवासर लक्ष्मीवासर युक्तायां शुभनक्षत्रे हस्तानक्षत्र युक्तायां शुभनक्षत्रे शुभयोगे शुभकरणे एवं गुण सकल विशेषण विशिष्टायां शुभतिथौ श्रीमान् श्रीमतः गोत्रस्य नित्य तुलसी गोत्रोद्भवस्य మీ నక్షత్రం పేరు చెప్పుకోండి. భరణి నక్షత్రం మంజునాథ్. అపభరణీ నక్షత్రే మేషరాశో జాతస్య మంజునాథ్ నామధేయస్య ధర్మపత్ని సమేతస్య విశాఖ నక్షత్రే తులారాశో జాతవత్యాः దేవీ నామధేయవత్యాः अस्माकं मनोभीष्ट फलसिद्ध्यर्थं पूर्वाषाढ नक्षत्र जातस्य कुमारस्य सद्व्यवहारार्थं सकल सभा सत्पुरुष मध्ये नाम प्रकटन सिद्ध्यर्थं आसनाम्ना नक्षत्र नाम्ना व्यावहारिक नाम्ना च सदृष्करिष्ये। समीशानं जगतः स्वस्तु षट्पतिं धियञ्जन् भववसे भूमहे वयं पूषानो यथा वेदसा वसद्वृधे रक्षिता वायुर्दग्धस्वस्तये स्वाहा। ईशान्यं लोकपालकाय इदं नमः। हव्यवाहन श्रियं देहि मे हव्यवाहन ओम नमः इति इट्ला पట్టుకో। చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యः శుభం భవతు। త్రయార్షేయ ప్రవరాన్ త్రయార్షేణమితి ప్రవరాన్విత ఆంగీరస పౌరపుత్స రసతస్య త్రయార్షేయ ప్రవరాన్విత నిత్య తులసి గోత్రోద్భవస్య మంజునాథ్ శర్మ నామధేయస్య. నమస్కారం చేసుకో ఇద్దరు కూడా. ధర్మపత్ని సమేతస్య ఇద్దరు నమస్కారం. అమ్మాయి పేరు కూడా చెప్పు. అహం భో అభివాదయే సద్వ్యవహారార్థం సకల సభా సత్పురుష మధ్యే నామ ప్రకటన సిద్ధ్యర్థం మాసనామ్నా నక్షత్రనామ్నా వ్యావహారిక నామ్నా చ సద్గుస్కరిష్యే. శ్రీ మాసనామ్నా చక్రీ నామా సుశ్రీ నక్షత్రనామ్నా పూర్వాషాఢ। నక్షత్ర నామ్న వ్యావహారిక నామ్న ఏం పేరు పెడుతున్నారో ఆ పేరు రాసేయండి. నామత్రయ అధిష్టాన దేవతాభ్యో నమః. శతాయుర్భవ. శతాయుర్భవ. సహస్రాయుర్భవ. కుడి చెవులో చిన్నవాడికి నువ్వేం పేరు పెట్టావో ఆ చెప్పు. అంగాత్ అంగాత్ సంభవసి హృదయాత్ అధిజాయసే వేదో why పుత్రనామాసి సజీవ శరదద్భవ సహస్రాయుర్భవ దీర్ఘాయుర్భవ. హనువిరాజ్ జయంతి రాజకుమార్ గారు నామకరణ మహోత్సవం, మనవడి నామకరణ మహోత్సవం సందర్భంగా బంగారు ఆభరణం సమస్త సౌభాగ్యం 10 కోట్ల సోమనాథ్ శర్మ గారు కుమారుణ్ణి ఆశీర్వదించి సమస్త సౌభాగ్యములో ఆయుర్భవ శతాయుర్భవ సహస్రాయుర్భవ. జయతి శ్రియాం వర్ధస్యమాయుష్యమారోగ్యమావిధ శోభమానం మచ్యతే ధాన్యం ధనం పశుం బహుపుత్రలాభం శత సంవత్సరం శతం దీర్ఘమాయు శతమానం భవతి శతాయు పురుషశతేంద్రియ. అందరూ ఆశీర్వాదం. ఆయుష్యేవేంద్రియే ప్రతిష్టతి. దీర్ఘాయుష్యాభివృద్ధిరస్తు పుత్రపౌత్రాభివృద్ధిరస్తు. అఖండ సువర్ణర్జితస్రజాం చంద్రాం హిరణ్మయీం లక్ష్మీం జాతమేదో. ఈ పాట is the first impression తెలియదు ఇంకా.